श्रीदेव्यः श्रीवीतरागाय नमः। ओम नमो हरते भगवते श्रीमते पास्थितंग्रह द्वादशगण प्रवेश शुक्लधन पवित्र सर्वज्ञ स्वामी सिद्ध परमात्मने परम सुखाय तिलक मही व्याप्त अनंत संसार चक्र परिमर्दना है अनंत दर्शन है अनंत ज्ञान है अनंत सुख है अनंत वीर्या त्रिलोक संग्रह सत्य ज्ञान सत्य ब्रह्मणे अनंत प्रणाम मंडल है ऋषि are का श्राप श्राप का प्रमुख शत्रु संग उपसर्ग नाशना घातिकरम नाशना घातिकरम नाशना अपवादम छिन्न विक्रम तेजो बल सौरी वीर शांतिम गुरु गुरु सर्वभ्यानंदनम सर्वगोकुलनंदनम सर्वग्राम नगर खेत करोड़ मटक पता द्रोण संभाय सर्वलोकानंदनम सर्वदेशानंदनम सर्वजमानंदनम सर्वं दुःख व्याधि व्यसन वर्जितम अवम क्षेमारोगम सुस्थिरस्तु दिदिशमस्तु कुलगत धान दानम चंद्र प्रभांश पूजमान लीनाथ वर्धमान पुष्पदान सीतना मनुष्य बुधनंद नेमिनाथ पासनाथ देव्य नमः। श्री शांतिस्तु शिवमस्तु जय शांतिकरा सर्व पाप विनाशना सर्व विघ्न विनाशनाय सर्व रोग मृत्यु विनाशनाय सर्व प्रकार छत्रपुत्र विनाश सर्व छाम डामर विनाशनाय ओम राम ह्रीं ह्रूं रः अस्य अवसनमा सर्व देश चित्र तथा सर्व विश्व तथा विमं संधार करता परिवार से श्री संकल्प जैन जी शन प्राणवासना सा परिवार से गौरव जैन जी रजनी जैन जी मेरू जैन जी की सफल अहिंसा यात्रा है तो शांति धारा शांति धारा शांति धारा सर्व शांति रिंकी जी मंजू जी अभिषेक जी समिति समस्त संस्थान अभिवादन परिवार से समस्त गंगानंदनम गुरुकुल परिवार से व्याधिम धनंतो व्याधिम धनंतो व्याधिम धनंतो सर्व शांति कुरु गुरु तुष्टिम कुरु गुरु पुष्टिम कुरु गुरु स्वाहा स्वाहा स्वाहा। शांति शिरो हृदय शासिनानां शांति निरन्तर तपो विभावितानां शांति कसाय जय जुम्बिति विवानां शांति स्वायुमयि मानवपागतानां सम्भोजिकानां प्रतिपालकानां यतीन्द्र सामान तपोधनानां षष्टिराष्ट्रस्य पुरोसुराज्ञा करोतु शान्ति भगवजिनेन्द्रं करोतु।